इन्द्रमेघासिनो बृहदिन्द्रवर्गेभिरक्किणाः इन्द्रम् वाणीरनुषता इन्द्रयद्धर्यो स च सम्मिश्रावचोयुजा इन्द्रो वज्रीहिरण्यजाः इन्द्रो दीर्घयचक्षसा सूर्यम् रोहयद्गिरि ऋगोभिरद्रीमैरयत् इन्द्रवाजेषु नोपसहस्रप्रधनेषु च उग्रभुग्राभिरुचिभिः इन्द्रम् वयम् माहाधर इन्द्रमर्भे हवामहे युजम् वृत्रेषु वज्रिणम् सनामृगन्नमम् चरुम् सत्रादावन्नपावृधि अस्मभ्यमप्रजिष्कुतः तुञ्जे तुञ्जेय उत्तरे स्तोमा इन्द्रस्य वज्रिणाः नविन्धे अस्य सुष्टुतिम् वृषा यूथे भवंसकः कृष्टीरियत्योजसा ईशालो अप्रजिष्कुतः एकश्चर्षणीनाम् वसूनामिरज्यति इन्द्रः पञ्चक्षितीनाम् इन्द्रम् वो विस्मृतस्परिहवामहेजनेभ्यः अस्माकमस्तु केवलः